साधनधारा मङ्गलम् साक्षात् ब्रह्मस्वरूपे प्रकटगुरुवरे प्रीतिकाष्ठां विधाय सङ्गेन स्वात्ममध्ये स्वयमपि च तथा ब्रह्मभावं प्रधाय कार्यात् तत्रैव भक्त्या प्रकटहरिसुधीर्दिव्यभावं निधाय सेव्यो ब्रह्मस्थदेवो भवभयतरणे स्वामिनारायणोऽयम् आज्ञोपासनसद्भाव पक्षाहि जीवजीवनम् देहि निश्चलनिष्ठार्थम् अक्षरपुरुषोत्तमे कृपासाद्योऽक्षरपुरुषोत्तमः दयार्णवः कृपासाद्यः प्रसादात् सुलभा कृपा ब्रह्मभावात् प्रसीदेच्च यक्षरपुरुषोत्तमः ब्रह्मभाववैभवः तस्माद्धि ब्रह्मभावोऽयं सम्यगिह निरूप्यते सर्वसाधनराशिस्तु यस्मिन्नन्तर्गतः सदा यद्वैभवात् परा शान्तिः कर्मालेपोऽप्यवाप्यते सुकरः कर्मयोगश्च देहभावनिवारणा स्वजने ममताभावः स्त्रीविषयादिनाशनम् परभक्त्यधिकारित्वं जीवन्मुक्त्यनुभावनम् दिव्यभावोऽक्षरप्राप्तिरित्यादि सहजं भवेत् इहोच्यते ब्रह्मभावो ब्रह्मसङ्गप्रभावितः ब्रह्मभावव्याख्या ब्रह्मगुणसमावाप्तिर्भक्तये परब्रह्मणः ब्रह्मप्रसङ्गजादिव्या कीर्तिता ब्रह्मरूपता गुरोर्ज्ञानमिव ज्ञानं वर्तनमपि तत्समम् देहार्पणं तथा भक्तौ ब्रह्मात्मैक्यं तदुच्यते जीवेश्वराणां ब्रह्मतः तत्त्वतो भेदः वेद्धव्यं भिद्यते वेद्दुः साहित्यं भेदयोजकम् तितीर्षोः सेतुभेदाच्च श्रुत्युक्तं ब्रह्म भिद्यते मतिजातिगुणस्थान कालस्थित्यादिसाम्यतः सौहार्द्याद्वा विना भावाद् भिन्नेप्येकत्वभाषणम् एवं जीवेश्वरा नित्यं भिन्नः स्वरूपतोऽपि ते ब्रह्मगुणादिसाम्येन तदैक्यपदभाजिनः सामानाधिकरण्यन्तु समेष्वपि भवेद्गुणैः पित्तरसोपजायते
मित्रादौ देवभावादौ भिन्नेऽपि भावयोजना साम्यादावेवकारस्य प्रसिद्धेर्लोकवेदयोः ब्रह्मैव भवतीत्यादौ तथैवार्थो न चान्यथा। इत्थं सर्वैक्यशब्देषु कुर्यादर्थविधिं तथा यथाक्षरात्मनोर्नैव स्वरूपैक्यप्रसञ्जनम्। अन्यथा पञ्चभेदानां प्रोक्तानां हरिणा स्वयं सर्वशास्त्रप्रसिद्धानां खण्डनात् स्यादनर्थधीः। गीतायां ब्रह्मभाववर्णनम्। विषीदन् कृपयाविष्टो यश्रुपूर्णाकुलेक्षणः ब्रह्मभूतः प्रसन्नात्मा यथा भवेत्तथा जगौ। स्थितप्रज्ञो द्वितीयस्थस्तृतीये यात्मतृप्तता तत्त्वदर्शी प्लवो ज्ञानी तुर्ये ब्रह्माग्निसन्निभः। पञ्चमे ज्ञानवाच्यः स्यात् मुनिर्मुक्तश्च पण्डितः स्थिरप्रदीपवच्चेता योगी षष्ठोपवर्णितः। सप्तमे स्वात्मतुल्योऽयं ज्ञानी शब्देन कीर्तितः स्मृतः प्रणवरूपेण व्याहरणेष्टमे पुनः। परोपयमनोपायो दशमे बुद्धियोगतः ज्ञानदीपोपमो नित्यं रमते परमात्मनि। द्वादशोक्तः प्रियो भक्तो गुणातीतश्चतुर्दशे सर्वाध्यायोपसंहारे ब्रह्मभूतोऽन्तिमे पुनः। एवं सर्वासु गीतासु ब्रह्मस्थितिनिरूपणात् ब्रह्मणो मानवं रूपं ब्रह्मभावाय सिद्ध्यति। ब्रह्म सर्वगुणावाप्तिस्तद्भावेनैव वाञ्छिता कल्याणे तूपयुक्ताये तद्गुणमात्रसङ्ग्रहात्। कार्याख्यानादपूर्वत्वं ब्रह्मभावस्य सिद्ध्यति अन्यथा स्याद्विधिर्व्यर्थस्तद्भावप्रतिपादकः। परब्रह्मणि भक्तिं तु ब्रह्मभावोऽप्यपेक्षते किमपि साधनं भक्तिं विना नैव प्रसिद्ध्यति। एकान्तिकधर्मः धर्मो ज्ञानं च वैराग्यं भक्तिश्चैतैस्त्रिभिर्युता। ज्ञेय एकान्तिको धर्मः प्रभुप्रसादसाधनम्। अयं भागवतो धर्मः सम्बन्धादुच्यते हरेः
यस्य संस्थापनार्थाय संभवस्तु हरेरिह। अस्माद्धिसुतरां न्यूना धर्मा वर्णाश्रमोचिताः केवला भक्तिहीनाश्च भगवद्योगवर्जिताः। भक्तेरेवेह प्राधान्यं धर्मादिकचतुष्टये भक्तेरङ्गतयैवैषां साधनत्वप्रबोधनात्। धर्मः आज्ञा हरेर्गुरोश्चैव सदाचारादिरूपिणी। शास्त्रादेशात्मको धर्मो विधिनिषेधलक्षणः। ब्रह्मचर्यगृहस्थौ च वानप्रस्थस्तथा यतिः। चत्वार आश्रमायेते व्यवस्थातः प्रकीर्तिताः। विप्रः क्षत्रश्च वैश्यश्च शूद्रश्चेति चतुष्टयम्। वर्णविभजनं प्रोक्तं सर्वाभ्युदयहेतुकम्। श्रेष्ठो न ब्रह्मणो ज्ञेयो जात्यैव चेद्गुणैर्विना। नैव शूद्रः कनिष्ठश्च जात्या मिथ्यामतिर्हि सा। सदाचारादिनिष्ठो यः क्वापि वर्णस्थितो भवेत् स एव साधुर्मन्तव्यः श्रेष्ठश्च धार्मिको बुधैः। सगरामादयः श्रेष्ठाः साधवो धार्मिका मताः। ब्राह्मणवच्च पूज्यास्ते जात्या शूद्रा हि यद्यपि। ज्ञानम् ब्रह्मरूपात्मरूपाद्या आत्मनिष्ठादयस्तथा। उपदेशे प्रयुक्ता ये पर्यायः पारिभाषिकाः। आवृतो ज्ञानपेक्षो यः स्वावरणनिवारणे। शक्तश्चेत्तत्कथं बन्धो यशक्तोऽन्यमपेक्षते। स चान्यः परमात्मा वा साक्षात् ब्रह्मात्मको गुरुः। अतो नात्मसमुद्धारो विना तौ शक्यसम्भवः। सच्छब्देनाक्षरं ग्राह्यं तत्त्वं स्याद्ब्रह्मभावना। ब्रह्मरूपः स्थितस्तस्मिन् एतादृगात्मवानिह। ब्रह्मविभावनाधिक्यात् परब्रह्मसुयोगतः। विशिष्टायात्मनिष्ठेयं हरिणा प्रतिपादिता। अहमात्मास्म्यहं ब्रह्म ब्रह्मरूपे मयि प्रभुः इति साक्षात् ब्रह्मयोगात् यो भावः सात्मरूपता। या परमात्मयोगेन
शून्या च ब्रह्मभावतः निर्बीजा विफला प्रोक्ता सबीजो भययोगयुक् एवं हि निश्चिते यत्र केवलात्मनिरूपणम् तत्रापि युभयं ग्राह्यं तद्विना तदभावतः आधिक्यमपि नास्माकं परबोधार्थमुच्यते सिद्धान्ते तु भयं भाति नातोऽधिकपदैषणा एवं विशिष्यते पूर्वा सहजानन्दबोधिता या ब्रह्मरूपिणी प्रोक्ता यात्मनिष्ठा वचोऽमृते वैराग्यम् ब्रह्मपरात्मभिन्नेषु रागाभावो विरागता ज्ञानांशसहिता नित्यं भक्त्युपकारिणी भवेत् भक्तेर्यद्वर्धकं तद्धि भक्तो वैराग्यमाप्नुयात् दुष्टं तदन्यथा मोघं श्रेयोऽवरोधकं त्यजेत् भक्तिस्तु सहजानन्दे माहात्म्यज्ञानभूषिता दिव्यानन्या परा प्रीतिर्लौकिकभाववर्जिता भक्तिर्नानाविधा प्रोक्ता श्रवणकीर्तनादिका भक्ताभिरुचिभेदाद्धि तत्र वैविध्यदर्शनम् आश्रयोपासनाध्यान सेवादिकं च यद्भवेत् भक्तिविशेषरूपं तत् परात्मप्रीतिसंभृतम् सर्वकर्ता समुत्कृष्टः साकृतिः प्रकटः सदा इत्यादिगुरुलब्धाधिर्ज्ञेया हरेरुपासना प्रत्यक्षभक्तिरेवोक्ता श्रेष्ठा कृत्स्नफलप्रदा नारायणस्वरूपेतो गुरुहरौ विधीयते गुरुहरिप्रसन्नतौपैकसाधनान्तरसङ्ग्रहः हेयः केवलतर्कस्तु दिव्यतत्त्वसुनिर्णये अप्रसरादशक्तत्वाद् अनेकान्तार्थबोधकात् दुस्तर्कः सुतरां हेयः कुबुद्धेर्जायते यतः हठादज्ञानतो वापि दुराशयाच्च सत्यः स्वयं प्रतिष्ठया हीनात् सिद्धान्तस्थापनं कुतः सत्यं न मृग्यते तर्कैर्मार्गितं हि दृढायते श्रद्धादार्ढ्याय सत्तर्कः शास्त्रगुर्वनुगः पुनः श्रद्धामूलः पुरस्कार्यो गुर्वादेशान्न चान्यथा
इन्द्रियसंयमो माया विकारादिविदारणम् एकान्तधर्मपुष्टिश्च स्वात्मनि ब्रह्मरूपता माहात्म्यसहितः सम्यं निश्चयः परमात्मनः मोक्षः सर्वार्थसिद्धिर्हि प्रत्यक्षब्रह्मसङ्गतः परमैकान्तिको भक्तः साधुः सत्पुरुषश्च सन् एकान्तिको गुरुः साक्षात् महापुरुष आदिभिः एकमेवाक्षरं ब्रह्म मोक्षोपायतया ध्रुवम् वचनामृतवाक्येषु नानाशब्दैः प्रदर्शितम् उत्साहोऽभ्यसनं धैर्यं विश्वासः संयमो बलम् सुहृद्भावस्तथैक्यं च दासत्वं गुरुसेवनम् प्रार्थना च मुमुक्षा च सहश्च गुणग्राहिता प्राप्त्यादिकानुसन्धानम् अन्तर्दृष्टिस्तथाह्निकम् एतानि साधनानि स्युर्गुरुप्रसन्नतायतः साक्षात् ब्रह्मप्रसङ्गस्तु तेष्वपि प्रमुखं भवेत्